गोप्य ऊचुः जयति तेऽधिकं जन्मना व्रजः श्रयत इन्दिरा शश्वदत्र हि दयितदृश्यतां दिक्षुतावकास्त्वयि धृतासवस्त्वां विचिन्वते शरदुदाशये साधुजातसत्सरसिजोदरश्रीमुषादृशा सुरतनाथ ते शुल्कदासिका वरदनिघ्नतो नेह किं वध विषजलाप्ययाद्व्यालराक्षसाद्वर्षमारुताद्वैद्युतानलात् वृषमयात्मजाद्विश्वतो भयादृषभते वयं रक्षिता मुहुः न खलु गोपिकानन्दनो भवानखिलदेहिनामन्तरात्मदृक् विखनसार्थितो विश्वगुप्तये सख उदेयिवान् सात्वताङ्कुले विरचिताभयं वृष्णिधुर्यते चरणमीयुषां संसृतेर्भयात् करसरोरुहं कान्तकामदं शिरसि धेहि नः श्रीकरग्रहं व्रजजनार्तिहं वीरयोषितां निजजनस्मयध्वंसनस्मित भज सखे भवत्किङ्करिः स्मनो जलरुहाननं चारुदर्शय प्रणतदेहिनां पापकर्शनं तृणचरानुगं श्रीनिकेतनं फणिफणार्पितं ते पदाम्बुजं कृणुकुचेषु नः कृन्धिहृच्छयं मधुरया गिरा वल्गुवाक्यया बुधमनोज्ञया पुष्करेक्षण विधिकरीरिमा वीरमुह्यति रधरसीधुनाप्याजयस्वनः तव कथामृतं तप्तजीवनं कविभिरीडितं कल्मषापहं श्रवणमङ्गलं श्रीमदाततं भुवि गृह्णन्ति ते भूरिदा जनाः प्रहसितं प्रियप्रेमवीक्षणं विहरणं च ते ध्यानमङ्गलं रहसि संविदो या हृदि स्पृशः कुहकनो मनः क्षोभयन्तिः चलसि यद्व्रजाच्चारयन् पशून् नलिनसुन्दरं नाथ ते पदं शीलतृणाङ्कुरैः सीदतीति नः कलिलतां मनः कान्तगच्छति दिनपरीक्षये नीलकुन्तलैर्वनरुहाननं बिभ्रदावृतं घनरजस्वलं दर्शयन् मुहुर्मनसि नः स्मरन् वीरयक्षसि प्रणतकामदं पद्मजार्चितं धरणिमण्डनं ध्येयमापदि चरणपङ्कजं शन्तमं च ते रमणनस्तनेष्वर्पयाधिहं सुरतवर्धनं शोकनाशनं स्वरितवेणुना सुष्ठुचुम्बितम् इतररागविस्मारणं नृणां वितरवीरनस्ते धरामृतम् अटति यद्भवानहनिकाननं त्रुटिर्युगायते त्वामपश्यतां कुटिलकुन्तलं श्रीमुखं च ते जड उदीक्षतां पक्ष्मकृदृशां पतिसुतान्वयभ्रातृबान्धवा नतिविलङ्घ्यतेऽन्त्यच्युतागताः गतिविदस्तवोद्गीतमोहिताः कितवयोषितः कस्त्यजन्निषि रहसि संविदं हृच्छयोदयं प्रहसिताननं प्रेमवीक्षणं बृहदुरः श्रियो वीक्ष्य धामते मुहुरतिस्पृहा मुह्यते मनः व्रजवनौकसां व्यक्तिरङ्गते वृजिनहं त्र्यलं विश्वमङ्गलं त्यजमनाक्चनस्त्वस्पृहात्मनां स्वजनहृद्रुजां यं निषूदनं यत्ते सुजातचरणाम्बुरुहंस्तनेषु भीताः शनैः प्रियदधीमहि कर्कशेषु तेनाटवीमटसि तद्व्यथतेन किंस्वित् कूर्पादिभिर्भ्रमतिभिर्भवदायुषां नः। श्रीमन्नारायण श्रीमन्नारायण श्रीमन्नारायण।